इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका साधना शर्मा बंजारा इति सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका साधना शर्मा आदौ मुख्याः वार्ताः प्रधानमंत्री नरेन्द्र मोदी महाराष्ट्रस्य वाशिम जनपदे पोहर देवी स्थले यायावर पंजारा इति विरासत संग्रहालयस्य उद्घाटनं कृतवान् त्रिशतोत्तर त्रयोविंशति सहस्र कोटि रूप्यकाणां कृषि क्षेत्रेण तथा पशुपालन क्षेत्रेण सह सम्बद्धानां योजनानां आरंभं करोति विदेश मंत्री डॉक्टर सुब्रह्मण्यम जयशंकर न्यगदत् यत् संघाई सहयोग संघटनस्य आगामिनी शिखरोपवेशन काले भारतं पाकिस्तानेन सह संबंधं विषयेषु चर्चां न करिष्यति जम्मू कश्मीरस्य कुपवाड़ा जनपदे अतिक्रमणस्य प्रयासं विफलं कुर्वद्भिः सुरक्षा बलैः आतंकवादिनः मारिताः अमेरिका ब्रिटेनयोः सैन्य बलानि यमने विद्रोहिणां समुदायस्य हौसी इत्यस्य नियंत्रणे द्वादशाधिक स्थलेषु आक्रमणम् अकुर्वन् अपि च महिला T20 क्रिकेट विश्व चषक स्पर्धायां अद्य शारजहा क्षेत्रे सायं सार्ध सप्तवादने इंग्लैंड दलं बांग्लादेश दलं सम्मुखी करिष्यति इदानीं वार्ताः विस्तरेण प्रधानमंत्री नरेन्द्र मोदी महाराष्ट्रस्य वाशिम जनपदे पोहर देवी स्थले यायावर बंजारा इति विरासत संग्रहालयस्य उद्घाटनं कृतवान् चतुर्तलीय शालायां त्रयोदश दीर्घाः सन्ति एताः चित्राणां माध्यमेन यायावर वर्गाणां बंजारा विरासतं प्रदर्शयन्ति वाशिमं उपगम्य प्रधानमंत्रिणा संत सेवा लाल महाराजस्य तथा संत राम राव महाराजस्य स्मारक स्थले पुष्पांजलिः समर्पितः संत सेवा लालः तथा संत राम रावः बंजारा इति अर्थः यायावरः समुदायस्य आध्यात्मिकौ नेतारौ आस्ताम् प्रधानमंत्रिणा पोहर देवस्थले जगदम्बायाः मन्दिरे दर्शनं पूजनं च कृतम् प्रधानमंत्री प्रायः त्रिशतोत्तर त्रयोविंशति सहस्र कोटि रूप्यकाणां कृषिक्षेत्रेण तथा पशुपालन क्षेत्रेण सम्बद्धानां योजनानां आरम्भं करोति पीएम किसान सम्मान निधि की 18वीं किस्त जारी करने का अवसर मिला देश के 9.5 करोड़ किसानों के खातों में आज 20,000 करोड़ रुपए ट्रांसफर किए गए हैं महाराष्ट्र की डबल इंजन की सरकार तो यहाँ के किसानों को डबल फायदा पहुंचा रही है नमो शेतकारी महासम्मान योजना के तहत महाराष्ट्र के 90 लाख से ज्यादा किसानों को करीब 1900 करोड़ रुपए दिए गए हैं अस्मिन् अवसरे केन्द्रस्य कृषि मंत्री शिवराज सिंह चौहानः मुख्यमंत्री एकनाथ शिंदे अन्ये च गणमान्याः जनाः उपस्थिताः सन्ति स्वीय एक दिवसीय यात्रायां श्री मोदी अद्य सायंकाले ठाणी नगरे प्रमुखाणां मेट्रो मार्गाणां तथा मार्गेण सम्बद्धानां परियोजनानां उद्घाटनं शिलान्यासं च करोति विदेश मंत्री डॉक्टर सुब्रह्मण्यम जयशंकर न्यगदत् यत् इस्लामाबादे अक्टूबर मासस्य 15-16 दिनांकयोः शंघाई सहयोग संघटनस्य आगामिनि शिखरोपवेशन काले भारतं पाकिस्तानेन सह संबंधं विषयेषु चर्चां न करिष्यति डॉक्टर जयशंकरः सबलं प्रोक्तवान् यत् शिखरोपवेशने तस्य सहभागिता बहुपक्षीय संबंधेषु केन्द्रिता भविष्यति जम्मू कश्मीरस्य कुपवाड़ा जनपदे अतिक्रमणस्य प्रयासं विफलं कुर्वद्भिः सुरक्षा बलैः आतंकवादिनः मारिताः
श्रीनगरस्थेन चिनार कोरेण एकस्मिन् जनसंपर्क माध्यम पटले प्रोक्तं यत् अतिक्रमणस्य प्रयास विषये गोपनीय सूचना संप्रापणे सति सैनिकाः जम्मू कश्मीरस्य आरक्षिणः संयुक्त रूपेण अभियानम् अकरोत्। अस्मिन् संघर्षे द्वौ आतंकवादिनौ हतौ। संस्कृत वार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। समम् एव अयम् कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सूचना संप्रापणे सति सैनिकाः जम्मू कश्मीरस्य आरक्षिणः संयुक्त रूपेण अभियानम् अकरोत्। अमेरिका ब्रिटेनयोः सैन्यबलानि यमने विद्रोहिणां समुदायस्य हौसी इत्यस्य नियन्त्रणे द्वादशाधिक स्थलेषु आक्रमणम् अकुर्वन्। अमेरिकीय अधिकारिणाम् अनुसारेण ई रावेन समर्थितस्य अस्य विद्रोहिणः समूहस्य प्रमुखानि शस्त्रास्त्र प्रणाली सैन्यनिलयः अन्यानि च प्रकरणानि निधाय आक्रमणं विहितम्। इदं सैन्य क्रियान्वयनम् अस्मिन् क्षेत्रे ईरान देशे ईदमानेन प्रभावेण अमेरिका ब्रिटेनयोः सञ्जातायाः चिन्तायाः अनन्तरम् अभवत्। केन्द्र शासनेन मराठी पाली प्राकृत असमिया बंगाली च भाषाः शास्त्रीय भाषत्वेन स्वीकृताः। अनेन ऐतिहासिक निर्णयेन भारतस्य शास्त्रीय भाषाणां संख्या षट्तः एकादश जाता। यतः अस्माकं सांस्कृतिक विविधतायां तथा ऐतिहासिक गौरवं विश्वस्तरे प्रकाशयिष्यति। उपराष्ट्रपतिः जगदीप धनखड़ः अवादीत् यत् पूर्वोत्तरं देशस्य हृदयम् आत्मा अस्ति। नवदिल्ल्यां कार्यक्रमं सम्बोधयन् धनखड़ महोदयः अब्रवीत् यत् पूर्वोत्तरः केवलं भौगोलिक क्षेत्रं न अपितु भारतस्य सारं प्रतिबिम्बयति। संस्कृति परम्पराणां प्राकृतिक सौन्दर्यस्य च जीवन्तं परिदृश्यमस्ति। उपराष्ट्रपतिना क्षेत्रस्य अस्य समृद्धम् आध्यात्मिकं प्राकृतिकं च धरोहरम् अवलोक्य तस्य जीवन्त संस्कृतेः उत्तम भोजनस्य जनानाम् ऊर्जायाश्च प्रशंसा कृता। छत्तीसगढ़े आरक्षिणा संघर्षे स्थलात् माओवादी इत्येषां त्रीणि पार्थिव शरीराणि निगृहीतानि। यः अबुझमाड़ क्षेत्रे सुरक्षाबलैः सह संघर्षे मृतकानां संख्या एकत्रिंशत् संजाता। नारायणपुर दंतेवाड़ा जनपदयोः सीम्नि नेन्दूर थुलथुली वने एषः संघर्षः तस्मिन् काले संजातः यदा तस्मिन् स्थाने माओवादिनां तत्स्थाने सूचना प्राप्ता आसीत्। आरक्षीरक्षकस्य विशेष कार्यबलस्य च संयुक्तं दलं निरीक्षण अभियाने आसीत्। प्रधानमंत्री नरेन्द्र मोदी अद्य खादी इत्यस्य विक्रयस्य अपूर्वाभिलेखस्य विषये प्रशंसाम् अकरोत्। सामाजिक अन्तर्जालीय पटले तेन देशवासिनां मध्ये स्वदेशिनं प्रति तीव्रगत्या वर्धमानस्य प्रवृत्तेः विषये टिप्पणी कृता। क्रीडा आईएसएफ जूनियर कनिष्ठ विश्व लक्ष्य संधान प्रतियोगितानां भारतीय लक्ष्य संधात्री विजयी अभवत् इति वार्ताः।